नमस्कारः, सुप्रभातम्। एषा कथा बहु पुरातना अस्ति। यदा अहं शिशुः आसं तदा मम माता माम् एषा कथा अवदत्। अहम् एतस्याः कथायाः भाषान्तरं स्वयम् अकुर्वम्, अतः यदि दोषाः सन्ति तर्हि क्षम्यताम्। एतस्याः कथायाः नाम बिडालस्य कण्ठे घण्टा। एकस्मिन् नगरे एकः भक्षापणः आसीत्। तत्र यथेष्टं मूषकाः उषितवन्तः। मूषकाणां कृते तत्र बहूनि खाद्यपदार्थानि आसन्। मूषकाः सकलान् स्यूतान् उत्कर्षितवन्तः, नाशितवन्तः च। ते तत्र किन्वरोटिकाः, चर्पटीः, फलानि च नाशितवन्तः। आपणिकः चिन्ताक्रान्तः अभवत्। अतः सः अचिन्तयत्, यदि अहं बिडालः स्वीकरिष्यामि, आपणस्य अन्ते स्थापयिष्यामि च, तर्हि मम आपणः सुरक्षितः भविष्यति। सः सम्यक् बृहत् बिडालः स्वीकृत्य आपणस्य अन्ते अस्थापयत्। बिडालः मूषकान् गृहीत्वा खादति, अतः सः सुखेन वसति स्म। मूषकः इदानीं स्वैरकेन चलितुं न शक्नुवन्तः। बिडालः अतिशीघ्रम् अस्मान् खादति, ते एतादृशी चिन्ताम् अकुर्वन्। मूषकाः एतस्याः समस्यायाः समाधानं कर्तुम् ऐच्छन्। अतः मूषकनायकः मूषकाणां प्रति सभाम् आहूयत्। एकः मूषकः अपृच्छत्, एतस्याः समस्यायाः समाधानं कोऽपि जानाति वा? एकः बुद्धिमान् मूषकः अवदत्, बिडालः मन्दं मन्दं शब्दं विना चलति। एषा वास्तविक समस्या अस्ति। यदा वयं बिडालस्य कण्ठे घण्टा बध्नीमः, तर्हि बिडालस्य आक्रमणम् अभिजानीमः, पलायनं कुर्मः च। सर्वेभ्यः मूषकेभ्यः एषः उपायः अरोचेत। एकः वृद्धः मूषकः अपृच्छत्, परन्तु बिडालस्य कण्ठे घण्टा कः बध्नाति? एषः लक्षमूल्यस्य प्रश्नस्य उत्तरं कोऽपि न ददाति। एतस्य लक्षमूल्यस्य प्रश्नस्य उत्तरं भवतः समीपे अस्ति वा? धन्यवादः। भवतः दिनं सम्यक् भवतु।